अचिन्त्यव्यक्तरूपाय निर्गुणाय गुणात्मने समस्तजगदाधार मूर्तये ब्रह्मणे नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वर गुरुर्साक्षात् ब्रह्म तस्मै श्री गुरुवे नमः। गुणचन कमलेभ्यो नमो नमः। नमः गुणचन कमलेभ्यो नमः। प्रणामांजलिं विनिवेद्य आरभ्यते। नमो नमः मित्राणि। अद्य पुनः वयम् उपस्थिताः सूर्यसिद्धान्तस्य जिज्ञासायां प्रवृत्तोऽसु। तर्हि ह्यस्तन दिने अस्माकं चर्चा प्राग्गतित्वं ग्रहाणां प्रागतित्वम् इत्यस्मिन् विषये जाता। तर्हि ग्रहाणां प्राग्गतित्वं कथं तद्सम्बन्धी सूत्रं सूर्यसिद्धान्ते सूर्यांशपुरुषेण उक्तं। तेन अस्माभिः ज्ञायते ग्रहा प्रागतिं धरति, ग्रहाणां प्रागतित्वं भवति। वस्तुतः ग्रहा पश्चिम दिशि गम्यमाना दिशन्ते, नक्षत्रैः सह ग्रहा पश्चिम दिशि गम्यमानाः दिशन्ते। वस्तुतः पश्चिम दिशि तेषां गमनं दृष्ट्वा नक्षत्रैः सह, तदा यतो हि नक्षत्राणि तु स्थिराणि, ग्रहाः तु गतिसूचकाः, यः गच्छति स एव ग्रहः। तर्हि ग्रहा गतिसूचकः अनेनैव नक्षत्रान् त्यक्त्वा ग्रहा अग्रे गच्छन्ति। अग्रे गच्छन्ति इत्युक्ते यदा अश्विनी नक्षत्रे अद्य श्वः भरणी नक्षत्रे यथा चन्द्रः स्वीक्रियते चेत् तदा अन्येषां कृते अपि तद्वदेव। चन्द्रस्य उदाहरणं किमर्थं सामान्यतया नीयते? यतो हि चन्द्रः एव तादृशी गतिं धरति यथा प्रत्यक्षतः द्रष्टुं शक्नुमः। यदि अस्मिन् काले इत्युक्ते यदि सद्य एव चन्द्रस्य दर्शनं क्रियते तर्हि 6 होराभ्यन्तरे 6 होरा पश्चात् 6 घण्टात्मके काले वा 15 घट्यात्मके काले यदि तस्य दर्शनं पुनः कुर्मः तदा तस्मिन् नक्षत्रे अग्रे सरणं प्रायः 3 अंशात्मकं तस्य गति भवति। अनेनैव अस्माभिः ज्ञायते चन्द्रस्य प्रागतित्वं। ह्यस्तन दिने रात्रौ अपि अस्माभिः आकाशदर्शनेन दृष्टम्। आदिनं तु नास्ति, प्रायः किञ्चित् दिनेषु आकाशदर्शनम् अस्माभिः करणीयं। यतो हि आकाशस्य सम्यक् ज्ञानं भवति, तदेव अग्रे ये केऽपि विषयाः अस्माभिः पठ्यन्ते तेषां सम्बन्धे सम्यक् ज्ञानं भवितुम् अर्हति। अतः आकाशस्य ज्ञानाय रात्रौ 10 वादनात् सपाद 10 वादनपर्यन्तं वा 20 निमेषाधिक 10 वादनपर्यन्तं कक्षा रात्रौ अपि प्रचलति। एतस्मिन् विषये प्रायोगिककक्षा सा। तस्यां कक्षायां तर्हि सूर्यसिद्धान्तविषये ये केऽपि विषयाः अस्माभिः पाठ्यते तेषां दर्शनं, तेषां वेधः कथं भवेत्, तेषां प्रत्यक्षीकरणं ये केऽपि सिद्धान्ताः अंशपुरुषेण प्रकाशिताः मया सुरं प्रति अस्माकं कृते अपि, तर्हि ते सिद्धान्ताः कथं व्यवहारे प्रासंगिकतां धरति न वा तत्सम्बन्धी अपि ज्ञानं भवितुमर्हति। अनेनैव अस्माभिः ज्ञायते यत् आकाशे ये केऽपि सिद्धान्ताः सन्ति तेषाम् आधारः तु अस्मिन् सूर्यसिद्धान्ते एव।
तेषां सिद्धान्तानाम् आधारेण एव अस्माभिः ज्ञायते यत् ग्रहाणां प्राग्गतित्वम्। ह्यस्तन दिने अस्माभिः चन्द्रविषये प्राग्गतित्वं दृष्टं। पुनः एकवारं किञ्चित् निमेषाय वा निमेषद्वये तर्हि भवान् माधव महोदय मम कृते अपि एडमिन् होस्ट करोतु। मम कृते अपि माधवन महोदय श्रूयते खलु? कथं कर्तव्यम् एकवारं तर्हि वद। मम मम पार्टिसिपेंट मध्ये हाँ मम नाम उल्लेखः यत्र अस्ति तस्मिन् तस्मिन् हस्तस्य हाँ अंगुष्ठं हाँ। तदा होस्ट आगच्छति तत्र तृतीय। मेक् होस् यस्। कृतं कृतं। धन्यवादः। तर्हि भवतः हस्ते एव अस्माकं समेषां आधारभूतोऽयं। तर्हि अत्र पश्यामः। अत्र पश्चिमदिशि मकरराशौ शनेः स्थितिः वर्तते। यदि चन्द्रस्य दर्शनं कर्तव्यं तर्हि पश्यन्तु एकवारं लियो सिंहराशेः दर्शनं। तर्हि इष्ट मध्ये सिंहराशेः तत्र मेलनम् अस्मिन् समये अस्ति। तर्हि पूर्वक्षितिजे राशिचक्रस्य यः भागः पूर्वक्षितिजे लगति तन्नाम लग्नं। तर्हि सिंहलग्नं प्रचलति। अनेनैव पूर्वक्षितिजे क्षितिजं नाम पीतवर्णीया या सरलरेखा दृश्यमाना भवति सा एव भवति अस्माकं क्षितिजम्। अस्माकं नाम यत्र अहं स्थितोऽस्मि। यदि भवान् तत्र सेटिंग मध्ये यदि भवतः स्थान उल्लेखः क्रियते चेत् तदा तस्य दर्शनं भवितुम् अर्हति। पश्यन्तु सिंह राशि लियो लियो अस्ति खलु। सिंह राशेः स्वरूपम् कैंसर कर्क राशेः स्वरूपम्।
मीनराशेः स्वरूपं पीसीस् नहीं मीनराशि नास्ति क्षमामि अत्र मिथुनराशेः दर्शनं कर्तव्यम् अत्र पश्यन्तु एकवारं कन्याराशौ पश्यन्तु अत्र चन्द्रस्य दर्शनं प्राप्तम् स्कॉर्पियो मध्ये रात्रौ अस्माभिः यदा दिष्टं ततः किंचित अग्रे अस्ति रात्रौ अस्माभिः अत्र दिष्टं परन्तु अधुना अत्र अस्ति अनयोः मध्ये यावदन्तरं भवति तावदेव चन्द्रस्य 10 वादनात् अद्य चतुर्वादनपर्यन्तं 6 होरात्मके काले एतावत् गति चन्द्रस्य पूर्वाभिमुखी गति भवति यतोहि चन्द्रः वृश्चिक राशौ चन्द्रस्य प्रत्येकस्मिन् राशौ चन्द्रस्य भोगकालः भवति राशौ प्रवेशकालः तर्हि भोगकालः भवति सपादद्विदिनात्मकम् तर्हि सार्धद्विदिनात्मकं क्षमामि सपाद दिवसेषु तर्हि तस्य गति यदा भवति तस्य केन केन क्रियते तर्हि एकस्मिन् दिने प्रायः त्रयोदशंसाः 20 कलामिता गति भवति द्वयोः दिने तर्हि षड्विंशतिः अंशाः 40 कलामिताः प्रायः तर्हि अन्यस्मिन् दिने तृतीय दिवसे 3 कलाः 20 कलामिता तावद् 30 अंशात्मकं भोगः भवति सार्धद्विदिवसेषु चन्द्रः एकं राशिं भुञ्जते तर्हि तस्मिन् अत्र चित्रे पश्यन्तु रात्रौ यत्र लघ्वाकारः बिम्बं मया कृतं तद् सूचयति ह्यस्तन दिने रात्रौ अधुना अत्र यदि होरात्मक पश्चात यदि तस्य दर्शनं कुर्मः तदा कदाचित् पृष्ठे एवमेव चन्द्रः गच्छति वृश्चिक राशिं त्यक्त्वा अग्रे गमनं भवति तस्य चन्द्रस्य तर्हि एतस्यां सरलरेखायां पूर्वादिशि गति भवति यदि पृष्ठे गम्यते चेत् तदा पश्चिमाभिमुखी गति वस्तुतः ग्रहाः पश्चिमे गमनं ग्रहाणां दृश्यन्ते यतोहि नक्षत्रैः सह तेषां गमनं भवति नक्षत्राणि तु पश्चिमदिशि एव गच्छन्ति यदि पश्चिम दिशि यदा गच्छन्ति ग्रहाः नक्षत्रैः सह पश्चिम दिशि गच्छन्ति तत्रैव किं स्यात् तत्रैव भवति पश्चिम दिशि गमनं ग्रहाणां पश्चिम दिशि गमनं दृश्यते यतोहि नक्षत्रैः सह तेषां स्थितिः अस्ति तेन किं ज्ञायते तेन ज्ञायते यत् ग्रहाणां पश्चिम दिशि गमनं
परंतु वस्तुतः नक्षत्रेषु गति नास्ति, ग्रहेषु गति अस्ति। ग्रह नक्षत्रान् विहाय यथा वृश्चिक राशेः एतद् स्वरूपं यथा हयस्तं दिने अस्माभिः लघ्वाकारः कृतः, ततः अग्रे गमनं जातम्, इतः अग्रे गमनं जातम्। यावद् अन्तरं भवति सा गति एव षड् होरात्मके काले कृतं। तर्हि तिर्यो एकस्मिन् अहोरात्रे वा चतुर्विंशति होरात्मके काले वा षष्टि घट्यात्मक काले सा गति प्रायः त्रयोदश अंशात् अधिका एव। तर्हि तद् संबंधी या गति भवति सा एव पूर्वाभिमुखी गति इति उद्घोष्यते। अनेनैव सम्यक्तया ज्ञातुं शक्नुमः ग्रहाणां परागतित्वं कथं तस्य संबंधी ज्ञानं कथं कर्तुं शक्नुमः। अनेनैव प्रकारेण ग्रहाणां परागतित्वम् इत्यस्य ज्ञानं कर्तुं शक्नुमः। तर्हि यन्त्रे, दूरवाणीयन्त्रे एप्लिकेशन् भवति स्काई मैप्, तद् इंस्टॉल करणीयम्। इतोपि स्टेल्लेरियम, सेलेस्टिया स्टेल्लेरियम अपि तत्र एप्लिकेशन् भवति। तर्हि तद् इंस्टॉल कृत्वा तर्हि सेटिंग मध्ये स्वस्थानस्य स्थापनं कृत्वा स्वस्मिन् स्थाने ये तारकाः प्रकाशिताः दृश्यन्ते तेषां स्थिति कस्मिन् नक्षत्रे वस्तुतः तस्य ज्ञानं भवितुमर्हति। अतः ग्रहाणां परागतित्वम् अत्रैव सिद्ध्यति। पश्चात् विजन्तोति जवान् नक्षत्रैः सप्तम ग्रहाः जीयमानास्तु लम्बन्ते तुल्यमेव सुमार्गकाः। परागतित्वं मतस्तेषां भग्नैपत्यङ्गति परिणामवशात् भिन्ना तद्वशात् भानि भुञ्जते। तर्हि ग्रहाणां पश्चिमदिशि चलनं किमर्थं भवति? यतोहि प्रवाहवायुना ग्रहा नक्षत्राणि च प्रेरयन्ति, पश्चिम दिशि गम्यमानाः दृश्यन्ते। तदा पश्चिम दिशि नक्षत्रान् परित्यज्य ग्रहा पूर्वं दिशि संचरति, पूर्वं दिशि गच्छति। तेन अस्माभिः ग्रहाणां परागतित्वम् अस्माभिः ज्ञायते। तर्हि परागतित्वं विज्ञाय तत्र ग्रहाणां गति कियता गति तदा उच्यते। ग्रहाणां गति तु समाना एव स्वस्वकक्षायां। तुल्यसंज्ञका इत्युक्ते गति द्विधा, योजनात्मिका कोणात्मिका च। योजनात्मिका गति ग्रहाणां समाना एव। यावद् किलोमीटर वा यावद् क्रोस् यावद् योजनात्मक मानं चन्द्रः एकस्मिन् दिवसे गच्छति तावदेव मानं भवति शनिग्रहस्य। परन्तु अनयोः भेदः कः? अनयोः भेदः अस्ति कक्षा, शनेः कक्षा वृत्ताकारी, चन्द्रस्य कक्षा लघ्वी। चन्द्रस्य कक्षातः बहु अधिक गुणितं भवति शनिग्रहस्य कक्षा। तर्हि अनेनैव कारणेन यावद् किलोमीटर यावद् योजनात्मक मानं चन्द्रः सृष्ट्यादितः भ्रमितं तावदेव शनि, तावदेव चन्द्रः, तावदेव भौमः, सूर्यादितः सर्वे ग्रहाः तावदेव योजनात्मक मानं भुञ्जितं सृष्ट्यादितः अद्यावधि पर्यन्तं। परन्तु भेदः अस्ति अनयोः वा एतेषु ग्रहेषु भेदः अस्ति। चन्द्रस्य कक्षा लघ्वीकारी, अनेनैव षड्त्रिंशाधिक-300 इत्यंशानां भोगकालः सपाद 39 दिवसेषु एव भवन्ति 12 राशि भोगकालः। परन्तु सूर्याय कृते स कालः अधिकः अपेक्षितः, 12 गुणितः, प्रायः 12 गुणितः कक्षा इति मन्ये सूर्यस्य। यतोहि 12 मासाः अपेक्षिताः सूर्यस्य भ्रमणकालाय। 37 अंशानां कृते सूर्यः प्रायः 1 वर्षात्मकं स्वीकरोति। तद्वदेव शनिग्रह 30 वर्षाणि स्वीक्रियते।
शनि ग्रहस्य द्वादश राशि भोगकालः भवति 30 वर्षाणि। अनेन अस्माभिः ज्ञायते ग्रहाणां प्रागतित्वम् अस्ति। प्रागतित्वं यदा भवति तदा योजनात्मिका गतिः समाना भूत्वापि ग्रहाणां कोणात्मिका गतिः भेदेन ग्रहाणां वैलक्षणा गतिः दृश्यमाना भवन्ति। यतो हि परिणामवशात् भिन्ना। यतो हि परिणाः नाम कक्षा पृथक् पृथक् स्यात्। चन्द्रस्य कक्षा लघ्वी, ततः अधिका बृहत्कारी कक्षा बुधस्य, ततः अधिका वृद्धकारी कक्षा अस्ति शुक्रस्य, ततः वृद्धकारी कक्षा अस्ति सूर्यस्य, एवमेव भौमस्य, एवमेव जीवस्य। सर्वाधिक दूरतमा कक्षा अस्ति शनि ग्रहस्य। अनेनैव अस्माभिः ज्ञायते यत् ग्रहाणाम् अंशात्मक गतिः दैनन्दिन गतिः पृथक् पृथक् स्यात्। वस्तुतः योजनात्मिका गतिः तु समाना एव, तुल्यमेव समार्गः इत्यस्य अभिप्रायः। तदा परिणामवशात् भिन्ना तद्वशात् भानि भुञ्जते। भानि भुञ्जते नाम नक्षत्राणां भोगः स्वस्व कक्षावशात् एव ग्रहः स्वल्पकालेन वा अधिककालेन कर्तुं शक्यते। अनेनैव ग्रहाणां प्रागतित्वम् अत्र सिद्धयति। वस्तुतः ग्रहाणां यदि प्रागतित्वं भवति तदा प्रागतित्वद्वारा किं सम्पादयति, कः भवति? प्रागतित्वं तु भवत्येव, परन्तु प्रागतिना किं किं सम्पादितं, तद् परिवर्तनं किं स्यात्? तदा उच्यते शीघ्रगस्तान्यथाल्पेन कालेन महताल्पगः तेषां तु परिवर्तेन पूष्णान्ते भगणः स्मृतः। शीघ्रगः तान् यथा अल्पेन कालेन। शीघ्रगः ये ग्रहाः सन्ति, वस्तुतः ग्रह तो न शीघ्रगति ग्रहाणाम् अस्ति न मंदगति अस्ति, परन्तु परिणामवशात् तस्य ज्ञानम् अस्माभिः क्रियते। चन्द्रस्य कक्षा लघ्वी, अतः चन्द्रः शीघ्रगामी। यतो हि यावत् योजनात्मक काले एक होरात्मके काले यावत् शनेः, यावत् सूर्यस्य, यावत् चन्द्रस्य योजनात्मक मानम एकस्मिन् अहोरात्रे भुञ्जितं, तावदेव मानम योजनात्मक मानम समानाः एतेषां सर्वेषां ग्रहाणां। परन्तु कक्षा लघ्वी चन्द्रस्य, वृहदाकारी शनिग्रहस्य, अनेनैव चन्द्रः शीघ्रगतिकः। यतो हि एकस्मिन् अहोरात्रे यावता योजनात्मिका गति कृता, तेन एव किं स्यात्, तेन एव बहु अंशानां प्रायः 13 अंशानां भोगः भवति तस्मिन्नेव काले। शीघ्रगः चन्द्रः अल्पेन कालेन भगणपूर्तिं करोति। भगणानां 12 राशीनां भोगः शीघ्रगतिकः चन्द्रः अल्पेन कालेन 12 राशीनां भोगं करोति। तद्वत् वस्तुतः महता अल्पगः इत्यनेन किं स्यात्? महता अल्पगः इत्यनेन येषां ग्रहाणां कक्षा महता अस्ति, तदा ते स ग्रहः अल्पगः कालेन एव ग्रहाणां 12 राशीनां भोगः कर्तुं शक्यते। यथा शनि महता कक्षा शनि ग्रहस्य अल्पगः कालेन एव, क्षमामि, महता कक्षा अस्ति अल्पगः यः अस्ति, अल्पगः नाम अल्पगतिकः। गा शब्दः गतिसूचकः। पुनः एकवारं क्षमामि, कदाचित् मध्ये प्रमादं मया उपस्थापितं, तर्हि प्रमादं विहाय पुनः एकवारं। शीघ्रगः नाम शीघ्रगतिकः, अल्पगः नाम मंदगतिकः। शीघ्रगतिकः चन्द्रः, अल्पगतिकः शनि। शीघ्रगतिकः ग्रह अल्पेन कालेन भगणं पूरयति, अल्पेन कालेन भगणं पूरयति वा राशीनां भोगं करोति, नक्षत्राणां भोगं करोति।
शीघ्रगतिकः ग्रह चन्द्रः। तर्हि अल्पगतिकः महता कालेन, अल्पगतिकः शनि महता कालेन अंशभोगं वा राशिभोगं वा नक्षत्राणां भोगं राशिभोगं वा द्वादश राशीनां भोगं करोति। यथा अस्माभिः पूर्वमेव श्रुतं 30 वर्षेषु शनेः भोगकालः भवति, 30 वर्षेषु भोगकालः भवति भगणपूर्त्यर्थं पूर्त्यर्थं। तर्हि 30 वर्षाणि अपेक्षितानि शनिग्रहस्य कृते। तर्हि एक राशि भोगकालः शनिग्रहस्य भवति शार्दद्विवर्षात्मकं। तर्हि परन्तु सूर्यस्य तथा नास्ति। सूर्यस्य राशिमेकं भोगकालः एकमासात्मकं। तर्हि 12 राशि भोगकालः 12 मासाः वा वर्षात्मकं। तद्वत् चन्द्रस्य एक तर्हि एक राशि भोगकालः प्रायः सपाद द्विदिवसात्मकं। तर्हि तस्मिन् सार्धद्विदिवसात्मके काले तर्हि 30 अंशानां राशिमेकस्य भोगः, 13 अंशानां भोगः प्रत्येकस्मिन् दिने। तर्हि तद्वत् एव द्वितीयदिने प्रायः सा एव गति यदि सामान्यतया चलति तदा सपाद दिवसात् व सार्धद्वि दिवसेभ्यः मध्ये एव तस्य कालेन एव राशेः भगणं भवितुमर्हति। तर्हि 12 राशीनां भोगकालः चन्द्रस्य भवति साव्यव 29 दिवसात्मकम्। तेन अस्माभिः ज्ञायते शीघ्रगतिकः चन्द्रः अल्पेन कालेन नक्षत्राणि वा राशीन् वा भगणं पूरयति। परन्तु अल्पगः शनि महता कालेन नक्षत्राणि वा राशीन् वा भगणं पूरयति। तेषां तु परिवर्तेन पोषणान्ते भगणः स्मृतः। तेषां तु परिवर्तेन इत्युक्ते तेषां भ्रमणेनैव राशि परिवर्तनेनैव नक्षत्र परिवर्तनेनैव पोषणान्ते भगणः स्मृतः। पोषणान्ते भवति, पोषणान्त नाम रेवत्यन्तं संचरणं भवति, तस्यैव संज्ञा भगणः स्मृतः। भगणः तस्य किमर्थं पोषणान्तमत्र रेवत्यन्तं, रेवत्यन्त कृते पोषणान्त शब्दः किमर्थं प्रयुक्तः? यतो हि रेवती नक्षत्रस्य स्वामी ग्रहः यः अस्ति स पूषा। पूषा सूर्यस्य पर्यायाः ये सन्ति तेषु पूषा शब्दः। यदा रेवती नक्षत्रे सूर्यस्य स्थितिः स्यात् तदा उच्यते या रेवती नक्षत्रे सूर्यस्य यदा स्थितिः तदा तस्य संज्ञा पूषा दीयते। यतो हि तस्य स्वामी रेवती नक्षत्रस्य पूषा। वस्तुतः पूषा नक्षत्रे पूषा बोधनेन रेवत्यन्त, पोषणान्त बोधनेन रेवत्यन्तं। यतो हि रेवत्यन्तं मीनान्तम् अपि भवति, अतः मीनान्तं भगणः स्मृतः अपि वक्तव्यम्, रेवत्यन्तम् अपि वक्तव्यम्। तर्हि अनयोः भेदः नास्ति। भगणानां पूरति तु अश्विनी नक्षत्राद् आरभ्य रेवत्यन्तं यदा भवति तदा भगण पूरति। भगण नाम अश्विनी नक्षत्रादारभ्य पोषणान्तं वा रेवत्यन्तं भगणः। तद्वत् अन्येषां ग्रहाणां नास्ति। तर्हि राशीनामपि मेषादारभ्य मीनान्तम् अपि भगणः। यतो हि भागण शब्देन राशीनां समूहो वा नक्षत्राणां समूहो अनयोः अर्थे प्रयुक्तुं शक्यते। अनयोः अभेदः। यतो हि एकस्मिन् राशिचक्रे 6+300 अंशाः
तेषु अंशेषु यदि नक्षत्राणां विभाजनं क्रियते चेत् तदा त्रयोदश अंशाः विंशतिकलामिता एक नक्षत्रस्य मानं भवति। यदि षष्ट्याधिक षष्ट्याधिकत्रिशतम् अंशानां कृते यदि द्वादशभिः विभज्यते तदा 30 अंशात्मकं राशिमेकः, राशिमेकस्य मानं 30 अंशात्मकम्। एवमेव प्रकारेण भगन शब्देन राशीनां समूहो वा मेषादितः मीनान्तं राशीनां समूहो नाम भगनः, तदवचने व अश्विन्यादारभ्य रेवत्यन्तं भोगः वा नक्षत्राणां भोगः अनयोः अभेदः अस्ति। अभेदः नाम तर्हि भगण नाम शब्देन राशीनां समूहो नक्षत्राणां समूहो इति अस्माभिः गृह्यते। अनेन अस्मिन् श्लोके किं ज्ञातव्यं? शीघ्रगतिकः ग्रहाः ये सन्ति ते अल्पेन कालेन एव पोषणान्तं गच्छति, भगणं पूरयति। ये अल्पगतिकः ग्रहाः सन्ति ते महता कालेन भगणान् पूरयति वा रेवत्यन्तं गच्छति। रेवत्यन्तम् इत्युक्ते एकभगणः। अश्विनीतः आरभ्य रेवत्यन्तपर्यन्तं चन्द्रः यदा गच्छति तदा चन्द्रस्य एकभगणः, पुनः अश्विनी नक्षत्रादारभ्य रेवत्यन्तं गच्छति द्वितीय भगणः। एवमेव प्रकारेण ग्रहाणां भगणाः अस्माभिः ज्ञायते। कियन्तः भगणाः ग्रहाणां सृष्ट्यादितः व्यतीताः वा भुक्ताः तेषां ज्ञानम् अग्रे कदाचित् भविष्यत्येव। तेषां परिवर्तनेन नाम तर्हि तेषां तेषां ग्रहाणां गतिना भगणपूर्ति जायते। तर्हि अग्रे अस्ति टीकायाम् एकः श्लोकः उपस्थापितः, तद् श्लोकम् एकवारं पश्यामः। एकवारं पश्यन्तु अत्र किं लिखितं। शीघ्रगः शीघ्रगस्तान्यथाल्पेन कालेन महताल्पगः तेषां तु परिवर्तेन पौष्णान्ते भगनः स्मृतः। शीघ्रगतिकः तान् यथा अल्पेन कालेन भगण भोषणान्तं नाम भगणं पूरयति, तावद् अपेक्षा अल्पगतिकः शनि महता कालेन पोषणान्तं भगणं पूर्तिं करोति। अत्र एकवारं टीकायां कश्चन श्लोकः उपदिष्टः भास्करेण, यदा उक्तः कक्षाः सर्वा अपि दिविशदां चक्रलिप्ताङ्किताः ता वृत्ते लघ्व्योः लघुनि महती स्युर्महत्यश्च लिप्ताः तस्मादेते शशिज शशिज शशि शशिज भृगुजादित्यादि भृगुज आदित्य भौमेज्य मंदा
मंदाक्रांता इव शशधरात् भान्ति यान्ति क्रमेण। तर्हि अत्र ग्रहाणां कक्षा कीदृशी अस्ति? चक्रलिप्ताङ्किताः। चक्रलिप्ताङ्किता इत्युक्ते चक्र नाम द्वादश राशीनां चक्रं वा 27 नक्षत्राणां चक्रं तस्य लिप्तादिमानं कर्तव्यं। लिप्तादिमानम् इत्युक्ते किं? तर्हि कलात्मकमानं कर्तव्यं। कलात्मकमानं यदि क्रियते चेत् तदा भवति षड्शतानि अधिक 1,विंशतिसहस्र कलात्मकं मानं भवति एक चक्रस्य वा राशिचक्रस्य नक्षत्रचक्रस्य। दिवि सदां सूर्यादीनां ग्रहाणां सर्वेषां कक्षा 30 अंशात्मकमेव। तर्हि कक्षा लघ्वी वा भवतु महदाकारी वा भवतु तेषां मानं तु 6+300 अंशात्मकमेव। तर्हि कक्षा बृहदाकारी अस्ति, एतस्य अधिकाः अंशाः एकस्मिन् राशिचक्रे अस्ति। चन्द्रस्य कक्षा लघ्वी अस्ति, अतः तस्य अंशात्मकं मानं चक्रस्य न्यूनं स्यात्, तथा नास्ति। अनयोः अंशात्मकदृष्ट्या भचक्रदृष्ट्या मानम् अंशेषु वा कुर्वन्तु, कलात्मकं वा कुर्वन्तु, तर्हि भेदः नास्ति। वृत्ते लघवो लघुनि यस्य कक्षा वृत्तं लघु अस्ति तस्य कक्षा अपि लघ्वी। महती स्यु महत्यश्च लिप्ताः। ये महता कालेन ग्रहाणां भोगं करोति तेषां कक्षा अपि महती। तदा तत्र स्युर्महतश्च लिप्ताः। तर्हि कलात्मक भोगः ये ग्रहा येषां ग्रहाणां कक्षा लघ्वी ते अल्पेन कालेन राशीन् वा नक्षत्रान् भुञ्जति। येषां कक्षा वृहदाकारी ते महता कालेनैव ग्रहाणां भोगं करोति। एवमेव प्रकारेण ग्रहाणां गतेः ज्ञानम् अस्माभिः कर्तुं शक्नुमः। तर्हि अत्र मंदाक्रांतात् इव शशधरात् भान्ति अंतःक्रमेण। मंद आक्रांतात् इव शशधरात् भान्ति अंतःक्रमेण। क्रमेण नाम अधोधक्रमेण। अत्र ग्रहाणां कक्षा ज्ञानाय क्रमद्वयम्। अधोधक्रमः ऊर्ध्वोर्ध्वक्रमः। यदि अधोधक्रमः यदि स्वीक्रियते चेत् सर्वाधिक दूरतमा कक्षा शनिग्रहस्य, तथा किंचित सन्निक्षा कक्षा अस्ति जीवस्य, तथा किंचित सन्निक्षा कक्षा अस्ति भौमस्य, तद्वदेव सूर्यस्य, तदनु शुक्रस्य, तदनु बुधस्य, तदनु चंद्रस्य। भूमेः सर्वाधिक समीपतमा कक्षा अस्ति चंद्रस्य, दूरतमा कक्षा अस्ति शनिग्रहस्य। तेनेव अस्माभिः किं ज्ञायते यत् मंदादारभ्य शशधर नाम चंद्रम यावत् भान्ति यान्तः क्रमेण अधोधक्रमेण एव कक्षाः सन्ति। तस्माद् एते इत्युक्ते तर्हि कक्षा लघ्वी वृहदाकारी। अयं कारणं तेनैव कारणेन शचिजः नाम शचिपुत्रः बुधः, भृगु नाम शुक्रः, भृगुजः अत्र भृगु नाम भृगुपुत्रः भार्गवः अर्थात शुक्रः। सर्वाधिक भूमेः सर्वाधिक सन्निक्षा कक्षा चंद्रस्य, तदा शचिजः बुधस्य, तदा भृगुजः शुक्रस्य, आदित्य सूर्यस्य, तदा भौमस्य, तदा इज्य नाम बृहस्पतेः दूरतमा कक्षा मंदः शनेः अस्ति। अयं क्रमः यः क्रमः अत्र लिखितः स क्रमः भवति ऊर्ध्वोर्ध्वक्रमः। ऊर्ध्वं चंद्रात् ऊर्ध्वम् अस्ति शशिजः बुधः,
चंद्रात् ऊर्ध्वम् अस्ति भृगुजः शुक्रः, भृगु भृगुजात् वा भार्गवात् ऊर्ध्वं कक्षा अस्ति आदित्यस्य, आदित्यात् ऊर्ध्वं कक्षा अस्ति भौमस्य, भौमात् ऊर्ध्वं कक्षा अस्ति इज्जे बृहस्पतेः, ततः कक्षा ऊर्ध्वं कक्षा अस्ति मंदस्य शनिग्रहस्य। एवमेव प्रकारेण कक्षायाः ज्ञानम् अस्ति, ऊर्ध्वोर्ध्वक्रमेण कक्षायाः ज्ञानं भवितुमस्ति। तर्हि तेन अस्माभिः ज्ञायते यत् ग्रहाणां कक्षा व्यवस्था, कक्षाणां व्यवस्था इत्युक्ते ग्रहाणाम् ऊर्ध्वोर्ध्वक्रमेण कक्षा अस्ति, सर्वाधिक भूमौ मध्ये अस्ति, ततः किंचित् दूरे यावदन्तरं भवति तावद् अन्तरस्य मानं भूगोलाध्याये सम्पादयति उपस्थाप्यते, तद् सम्बन्धि ज्ञानमपि अस्माभिः प्राप्यते, कदाचित् प्राप्स्यामः। तर्हि भूमि परितः चन्द्रकक्षा, चन्द्रकक्षा परितः किंचित् दूरे बुधस्य, बुधात् किंचित् दूरे शुक्रस्य कक्षा, शुक्रात् किंचित् दूरे कक्षा अस्ति सूर्यस्य, सूर्यात् किंचित् दूरे कक्षा अस्ति भौमस्य, भौमात् किंचित् दूरे कक्षा अस्ति जीवस्य, जीवात् किंचित् दूरे अस्ति कक्षा शनिग्रहस्य। एवमेव कक्षाणां क्रमः अस्माभिः ऊर्ध्वोर्ध्वक्रमेण ज्ञायते। ऊर्ध्वोर्ध्वक्रमेण नाम चन्द्रात् ऊर्ध्वं बुधस्य, बुधात् ऊर्ध्वं शुक्रस्य, शुक्रात् ऊर्ध्वं सूर्यस्य, सूर्यात् ऊर्ध्वं भौमस्य, भौमात् ऊर्ध्वं जीवस्य, जीवात् ऊर्ध्वं शनिग्रहस्य कक्षाः। एवमेव क्रमेण ऊर्ध्वोर्ध्वक्रमेण कक्षायाः ज्ञानं भवति। यदि अधोधक्रमेण आगच्छामः चेत् तदा दूरतमा कक्षा शनिग्रहस्य, किंचित् निकटे जीवस्य, किंचित् निकटे भौमस्य, किंचित् निकटे अस्ति कक्षा सूर्यस्य, किंचित् निकटे अस्ति शुक्रस्य, ततोपि किंचित् निकटे अस्ति बुधस्य, सर्वाधिक सन्निकटे कक्षा अस्ति चन्द्रस्य। अयं क्रमः अधोधः क्रमः। अधः ततः अधः ततः अधः, जीवस्य अधः जीवः, ततः अधः भौमः, एवमेव अधोधः क्रमेण कक्षायां ज्ञानं भवति। ऊर्ध्वोर्ध्वक्रमेण चन्द्रात् शनिं यावत्, अधोधः क्रमेण शनेः चन्द्रं यावत्। तर्हि कक्षाभेदे अपि अत्र जियोसेंट्रिक होलियोसेंट्रिक कश्चन शब्दः आंग्लभाषायां प्रयुज्यते। जियोसेंट्रिक नाम भूकेन्द्राभिप्रायिकी कक्षा। अस्माकं ये के अपि सिद्धान्ताः आर्षमुनिभिः प्रतिपादिताः, ते सिद्धान्ताः तु भूकेन्द्रिकी कक्षा स्वीकुर्वन्ति। परन्तु ये आधुनिकाः वैज्ञानिकाः सन्ति ते वदन्ति यत् सूर्यकेन्द्रिकाभिप्रायिकेन कक्षायाः ज्ञानं भवेत्। तर्हि अनयोः भेदं केवलं तावदेव यत्र भूमिकेन्द्रे अस्माभिः स्थापितं तस्मिन् स्थाने सूर्यस्य स्थापनं, यत्र अस्माभिः सूर्यस्य स्थापनं कृतं तस्मिन् स्थाने भूमेः स्थापनं। यथा एकवारं सूर्यकेन्द्रिकी कक्षां पश्यामः, होलियोसेंट्रिक कक्षां पश्यामः। सर्वाधिक केन्द्रमस्ति सूर्यः, ततः परितः सूर्यस्य परितः बुधस्य कक्षा, ततः परितः शुक्रस्य कक्षा, ततः परितः भूमेः कक्षा, भूमि कक्षा परितः भूमेः कक्षा एवमस्ति। तर्हि एवमस्ति चेत् तदा भूमेः कक्षां परितः चन्द्रः भ्रमति। अतः यत्र भूमेः कक्षा स्थापनीया तत्र एव चन्द्रस्य कक्षा स्थाप्यते। पुनः एकवारं सूर्यकेन्द्रे, ततः परितः बुधस्य कक्षा, ततः परितः शुक्रस्य कक्षा, ततः परितः भूमेः कक्षा, ततः परितः भौमस्य कक्षा, ततः परितः कक्षा अस्ति
जीवस्य ततः परितः सर्वाधिक दूरतमा कक्षा शनिग्रहस्य भौमाद आरभ्य शनिं यावत् एतेषां कक्षा भौम जीव शनि एतेषां कक्षायाम् अभेदः अस्ति। भूकेन्द्रिकी कक्षां वा स्वीकुर्मः, सूर्यकेन्द्रिकी कक्षां वा स्वीकुर्मः, तर्हि भेदः कुत्र अस्ति? बुध शुक्र अनयोः सूर्य भूमयोः मध्ये अनयोः स्थिति बुध शुक्रयोः। कदाचित् चन्द्रस्य स्थितिः अपि भवितुमर्हति, परन्तु यदि भूकेन्द्रिकी कक्षां स्वीकुर्मः तदा मध्ये भूमि, तदा चन्द्रः, यतोहि भूमिपरितः एव चन्द्रः भ्रमति, ततः बुधः, ततः शुक्रः, ततः सूर्यः। अत्रापि पश्यन्तु एकवारं, भूस्थाने सूर्य, सूर्यस्थाने भूस्थापनेन आश् अर्वाचीनानाम् आधारेण कक्षाज्ञानं भवितुमर्हति। तत्र भेदः नास्ति, तर्हि दृष्टिभेदः, यतोहि थियरी ऑफ रिलेटिविटी मया सिद्धान्तः उपस्थापितः। वृद्धः यः अस्ति तेषां पार्श्वे केचन जनाः आगच्छन्ति, तदा वदन्ति कश्चन काचन बाला केनापि सह गृहात् बहिः गता, तर्हि सः वृद्धः न अनुमीयते, न अनुमनन्ति। तर्हि सः वदति यदि मम सह यदि सा गच्छति चेत् तदा तदेव अहं स्वीकरोमि। तर्हि थियरी ऑफ रिलेटिविटी, भूमि, वयं तु भूमौ तिष्ठामः, यदि भूमौ तिष्ठामः तदा केन्द्रे भूमौ भूमि स्थापनमेव भवेत् इति अस्माकं आर्ट्स् मतम्, अस्माकं मनीषिणां वा सूर्यसिद्धान्ते भगवता सूर्यस्य आदेशः अस्माकं कृते अस्ति। यदा केन्द्रे अहमस्मि तं विचिन्त्य यदि चर्चां कुर्मः तदा एव भूमेः सम्यक् ज्ञानं भवितुमर्हति। यतोहि भूमौ तु पञ्चतत्त्वानां प्रभावः अस्ति एव। तर्हि सूर्ये यः कोऽपि गन्तुं न शक्नोति, तदा सूर्यस्य उपरि उपविश्य प्रभावः कथं भवेत् तस्य ज्ञानाय आवश्यकता एव नास्ति, यतोहि बहु दूरे अपि गमनं भवितुं न शक्नुमः। तदा किमस्ति, भूमौ वयं तिष्ठामः, निवसामः वा, तेनैव कारणेन भूकेन्द्रिकी कक्षा अस्माभिः करणीया इति आर्षमतं। तदा अग्रे उच्यते ग्रहाणां शीघ्रमन्दगतिका गति अत्र उपस्थापिता। कक्षावशात् शीघ्रगस्तान्यथाल्पेन कालेन महताल्पगः तेषां तु परिवर्तेन पोषणान्ते भग्नस्मृतः। विकलानां कलाषष्ट्या तत्षष्ट्या भागुच्यते तत्त्रिंशदा भवेद्राशि भग्नो द्वादशैव ते। विकलानां कलाषष्ट्या, अत्र कथं कथं भगण ज्ञानं भवति? भगणे 12 राशयः भवन्ति, एकस्मिन् राशौ 30 अंशाः, एकस्मिन् अंशे 60 कलाः, एकस्मिन् कलायां 60 विकलाः। तस्य अत्रापि अल्पात् अधिकं प्रति गच्छति, स्वल्पात् अधिकं प्रति, अधिकात् स्वल्पं प्रति गम्यते चेत् तदा भगण, ततः राशि। एकस्मिन् भगणे 12 राशयः, प्रत्येकस्मिन् राशौ 30 अंशाः, प्रत्येकस्मिन् अंशे 60 कलाः, प्रत्येकस्यां कलायां 60 विकलाः। एवमेव विकलानां कलाषष्ट्या, यदि 60 विकला तुल्य यदि भवति तदा कला भवति। विकलानां षष्ठ्या कला, यदि षष्ठ्या विकलाः भवन्ति तदा कला। तत्षष्ठ्या भाग उच्यते। षष्ठ्या कलानां भागः भवति। भागः नाम अंशः। भागः शब्दः, अंशः शब्दः, लवः शब्दः, मयूखः शब्दः, किरण शब्दः, एते शब्दाः अंशाय कृते प्रयुक्ते। लवः अधिकः, लवः अपि
के कुत्रचित् लभ्यते। तर्हि यदि विकलानां षष्ठी संख्या भवति तदा कला, यदि कलानां षष्ठी तुल्य संख्या भवति तदा भागः नाम अंशः तत्त्रिंशदा भवेदाशी। यदि भागाः त्रिंशत् सन्ति, भागाः नाम अंशाः त्रिंशत् संख्यकाः सन्ति चेत् तदा राशि, यदि राशि द्वादश, राशि द्वादशभिः द्वादशैव ते भग्नाः, तत्त्रिंशदा भवेद् राशि भग्नो द्वादशैव ते, द्वादशैव ते द्वादशैव राशिभिः भग्नः इति उद्घोष्यते। अत्र अल्पात् अधिकं प्रति गच्छति। यदि भग्नात् गणना कुर्मः, एकस्मिन् भग्ने द्वादश राशयः, एकस्मिन् राशौ त्रिंशत् अंशाः, एकस्मिन् अंशे षष्ठी कलाः, एक कलायां षष्ठी विकलाः। एवमेव प्रकारेण एकस्यां विकलायां षष्ठी प्रतिविकलाः, एकस्मिन् प्रतिविकलायां, एकस्यां प्रतिविकलायां षष्ठी प्रतिविकलाः। इतोपि सूक्ष्मतरः ज्ञानं कर्तुं शक्नुमः। एवमेव प्रकारेण अत्र एतावत्पर्यन्तं ग्रहाणां प्रागतित्वं, शीघ्रगतिकः कः, मंदगतिकः कः, किमर्थं शीघ्रगतिकः अधिकः कालः स्वीकरोति, मंदेन कालेन राशीन् भुञ्जति, मंदगतिकः किमर्थं द्वादश राशीनां भोगे अधिकं समयः स्वीकरोति। पोषणान्तः अपि अस्माभिः दिष्टः, रेवत्यन्त नाम पोषणान्तम्। अत्र विकला कला भाग अंश राशि भगण एतेषामपि संबन्धित ज्ञानमपि अत्र एतावत्पर्यन्तम् अस्माभिः प्राप्तं। तदग्रे उच्यते एतेषां प्रयोगः। प्रयोगः नाम तर्हि एतेषां भगणानां ज्ञानं तु कृतं, परन्तु तस्य प्रयोगः कथं भवति, तस्य मानस्य ज्ञानं कथं भवति, तत्सम्बन्धी चर्चा अग्रे भविष्यति। तर्हि तस्मिन् विषये तु श्वः चर्चां कुर्मः। एतावत्पर्यन्तं या चर्चा अस्माभिः कृता तस्य सारभूतं किम्? तर्हि ग्रहाणां, सर्वादौ ग्रहाणां गति ज्ञातव्या। किमर्थं तया गत्या एव नक्षत्राणां भोगं वा राशीनां भोगं भवितुमर्हति। राशीनां भोगेन एव भगणानां पूर्ति भवति। अर्थात् कोऽपि ग्रह अश्विनी नक्षत्रे संचरणं प्रारभ्य रेवत्यन्तं यदा संचरणं करोति, रेवती पर्यन्तं यदा संचरणं करोति तदा चन्द्रस्य भगणकालः। एवमेव अन्येषां ग्रहाणामपि अश्विनी नक्षत्रादारभ्य रेवत्यन्तं यदि भोगकालः यः अस्ति तस्य एव ज्ञानं भगणकालम् अस्ति। तर्हि भगणकालज्ञानं भवति। अनेनैव प्रकारेण समेषां ग्रहाणां भगणमानम् अस्माभिः ज्ञायते। तर्हि तत्र इतोपि कारणं शीघ्रगतिकः ग्रहः अल्पेन कालेन भगणान् पूरयन्ति। तर्हि यः मन्दगतिकः ग्रहः स दीर्घकालेन भगणान् पूरयति इति अपि उद्घोषितः। तर्हि भगणः इत्युक्ते विकलानां कला, विकलानां षष्ठ्या कला, कलानां षष्ठ्या अंशः, अंशानां त्रिंशता संख्या राशि, राशीनां द्वादश संख्या भवति भगणः। एतावत्पर्यन्तं भगणमानं। तर्हि भगणमानं नाम ग्रहाणां युगीय भगणमानानि अग्रे वक्ष्यति। भगणमानम् इत्युक्ते तर्हि चन्द्रः एकस्मिन् महायुगे कियन्तः भगणान् पूरयन्ति, बुधः एकस्मिन् महायुगे कियन्तः भगणान् पूरयन्ति, तद् सम्बन्धि ज्ञानं श्वः वक्ष्यामि।
अस्तु, अत्र अत्र विशेषः कः? अत्र विशेषः अस्ति कक्षा, कः ग्रहः मन्दगतिकः, कः शीघ्रगतिकः। केषाञ्चन केषां ग्रहाणां कक्षा लघ्वी या उत्तरोत्तर लघ्वी, केषाञ्चन केषाञ्चन ग्रहाणां कक्षा उत्तरोत्तर महती अस्ति। तर्हि तत्र यः प्रत्यहङ्गति या प्रत्यहङ्गति अस्माभिः दृष्टा, सा गति द्वारा एव अल्पगति ज्ञानं शीघ्रगति ज्ञानं भवितुम् अर्हति। तर्हि अत्र अग्रिम श्लोके केषाञ्चन केषां ग्रहाणां भगणमानम् अग्रे वक्षति। वस्तुतः ये केऽपि गतिसूचकाः ग्रहेषु गतिम् उत्पादकाः सन्ति, तेषां कक्षायाः मानमपि तत्र दीयते। तेषां मूलका ग्रहेषु या गति अस्ति, सा गति तु तस्य आधारः कः? या गति ग्रहाः कुर्वन्ति तेषाम् आधारः कः? तत्र कारणं किं? निमित्तिक कारणं किम् अस्ति तत्र? का निमित्तिकः? तदा उच्यते स्पष्टाधिकारे आदिमः श्लोकः। स्पष्टाधिकारे एतस्मात् अग्रे स्पष्टाधिकारः, तस्य अत्र प्रासंगिकता। तदा उच्यते अदिश्य मूलोकात् हरिओम अदिश्य मूलो, देखिए स्मरणं कदाचित् अदृश्यरूपाः कालस्य मूर्तयो भगनाश्रिताः। रूपा कालस्य मूर्तयो भगनाश्रिता शीघ्रमन्दोच्च पाताख्या ग्रहाणां गतिहेतवः। अदिश्यरूपा कालस्य, अदिश्यरूपाः कालस्य ये अदिश्यरूपाः सन्ति, ते के अदिश्यरूपाः? शीघ्रमन्दोच्चपाताख्याः। शीघ्रमन्दोच्चपाताख्याः एते अदिश्यरूपाः। अदिश्यरूपा कालस्य एते अदिश्यरूपाः। कालस्य किमर्थं? यतोहि एतेषां भोगेन भोगकालः अपि निर्दिष्टः। एते शीघ्रमन्दोच्चपाताः, शीघ्रोच्चमन्दोच्चपातः, एतेषामपि गति अस्ति। अतः गतिद्वारा कालस्य ज्ञानम् एतेषामपि भवति। अनेनैव अदिश्यरूपा कालस्य अदिश्यरूपाः के रूपाः? शीघ्रोच्चमन्दोच्चपाताख्याः एते अदिश्यरूपाः कालस्य अस्ति। यदस्य रूपा कालस्य मूर्तियो भगनाश्रितः। मूर्तिरूपः नाम तस्य रूपस्य आधारेण ग्रहाणां ज्ञानं भवति। तदा तस्य स्थानस्य संज्ञा ज्ञातुं शक्नुमः। तर्हि यद् मूर्तिरूपात्मकं शीघ्रोच्चमन्दोच्चपाताख्या, वस्तुतः मूर्तिशब्देन चक्षुभ्यां यद् दृश्यते तस्यैव संज्ञा प्रायः मूर्ति दीयते, परन्तु अत्र स्थानस्य संज्ञा, यतोहि शीघ्रोच्च मन्दोच्च पात एताः संज्ञा तु स्थानस्य संज्ञा, न तु पिण्डविशेषस्य। पिण्डविशेषस्य संज्ञा नास्ति, अतः पिण्डस्य दर्शनं भवितुं नार्हति। स्थानस्य संज्ञा अस्ति शीघ्रोच्चं मन्दोच्चं पातः, स्थानस्य संज्ञा। अतः स्थानस्य दर्शनं तु भवत्येव मूर्तित्वेन। अस्मिन् स्थाने सूर्यस्य उच्चः मन्दोच्चः, अस्मिन् स्थाने चन्द्रस्य पातः। तर्हि स्थान यत्र अस्ति तद् स्थाने अपि परिवर्तनं कदाचित् भवति। यथा बाल्यावस्थायां एका शमेषां गृहे एतादृशी स्थितिः एव। माता अस्माकं कृते वदति, चाँद
चंद्रः भवतः मातुलः, परंतु युवावस्थायां स एव चंद्रः प्रेयसी रूपेण व प्रेमी रूपेण तस्य दर्शनं भवति। ये चांद भी बहुत जुल्म ढाता है, बचपन में मामा और जवानी में महबूब नजर आता है। चंद्रस्य दर्शनं बाल्यावस्थायां मातुलः, चंद्रे एव मातुलः, परंतु युवावस्थायां स चंद्रः प्रियतमा प्रियतमा रूपः, अतः तेनेव अवस्थागत व्यवहारः तत्र भवति। यथा यथा अवस्था अस्ति शीघ्रोच्च मंदोच्च पातस्य तद्वत् एव तस्य ज्ञानं भवितुमर्हति। तेन एव ग्रहेषु गतिं भवति, यतो हि तत्र साक्षात् उच्यते अदृश्य रूपा कालस्य मूर्त्यो भगनाश्रितः। भगण रूपी मूर्ति एतेषाम् आधारीभूतः अस्ति, अर्थात शीघ्रोच्च मंदोच्च पात एतेषाम् एतेषाम् आधारेण एव ग्रहाणां भगणपूर्तिं भवन्ति। ग्रहाणां भगणपूर्ति एतेषाम् आधारेण एव भवति। तर्हि अदृश्यरूपा कालस्य मूर्तयो भगनाश्रितः शीघ्रमन्दोच्च पाताख्या ग्रहाणां गतिहेतवः। तर्हि एते एव गतिहेतुकः। गतिहेतवः के? शीघ्रोच्च मंदोच्च पाताख्याः ते दृश्य मूर्तिरूपाः, ते अदृश्य रूपाः, अदृश्य रूपी मूर्ति रूपाः। कालस्य अदृश्य कालस्य मूर्ति अदृश्य रूपी मूर्ति रूपाः एते शीघ्रोच्च मंदोच्च पाताख्या ग्रहाणां गति हेतुकः। तर्हि प्रासंगिकोऽयम् अत्र श्लोकः तेनैव मया स्पष्टाधिकारात् अत्र नीत्वा उपस्थापितं। तेनैव श्वः अग्रे चलामः। अत्रैव विरम्यते। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ सूर्य